त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पणं त्रिशाकै बिल्वपत्रैश्च अस्थिद्रै कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणं कोटिकन्या महादानं तिलपर्वतकोटय काञ्चनं शैलदानेन एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इंदुवारे व्रतं स्थित्वा निराहारो महेश्वरः नक्तं होष्यामो देवेश एकबिल्वं शिवार्पणं रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तदा तटाकय च सन्तानं एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रं च आयुधः शिवपूजनं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणं मया सह देवेश नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गं एकबिल्वं शिवार्पणं शालाग्रामेषु विप्राणं तटाकं दशकूपयोः यज्ञकोटिसहस्रश्च एकबिल्वं शिवार्पणं दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतो कोटिकन्या महादानम् एकबिल्वं शिवार्पणं बिल्वान् दर्शनं पुण्यं स्पर्शनं पापनाशनम् अथवा वदनं चैव सप्तजन्मं च भूपतिः सहस्रवेदपाठेषु ब्रह्मस्थापनमुच्यते अनेकव्रतकोटीनाम् एकबिल्वं शिवार्पणम् अन्नदानसहस्रेषु सहस्रोपनयनं तथा अनेकजन्मपापानि एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वं शिवार्पणम्। इति श्री बिल्वाष्टकं सम्पूर्णम्।